मया दत्तं गृहाण परमेश्वरया स्नानान्ते तदा शुद्धोदकस्नानं मात्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वायुकमिव बन्धना प्रचोरमुक्षेयमामृतात् तदि स्नानं माधवेकावनो परारिकं विष्णोर्सुसवाकिनः सुरभीमो मुखाकर्तृणायुं घितारिकः सांगाय सर्वसदा शिवाय नमः तदि स्नानं समर्पयामि ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवारसाश्विनाः शयताः शयताक्षुर्णस्य पशुपतये करणायामा अवर्तारौद्रानभोरूपाः पाजन्याः धृतं घृतपावनः पिबतमसां पावनः शर्करोदकस्नानं समर्पयामि ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवालसाश्विनाः शयताः शयताक्षोर्णस्योताय पशुपतये करणायामा अवर्तारौद्रानभोरूपाः भाजन्याः हरि ओं पंचदशः सरस्वती अभियन्ति सरस्वती तु पंचधासो देशे भवसरितः पयोदधीकृतमश्चैव मधुशर्करायद्विदं पञ्चामृतं मया नीतं स्नानार्थं पञ्चामृतस्नानान्ते ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिवालसाश्विनाः शयताः शयताक्षुर्णस्योताय करणायामा अवर्तारौद्रानभोरूपाः पाजन्याः तदनन्तरं महाअभिषेकः हरिः ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः सभूमिगुं सर्वतस्पृत्वादशाङ्गुलं पुरुष एवेदं सर्वं जभूतं जशदाभ्यं हुतामृतत्वशेषाणो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि पादोऽधैर्पुरुषः पादोऽसेह भवत्पुनः ततो विमन्यग्रामशासनानशने अभिभतो विराड जायत विराजो अधिपुरुषः सरातो अतिर्जगपचा भूमिमघो पुरः तस्मात् ज्ञातबहुतः संभृतं मृगराज्यं पशुराचक्रे वायुव्यानारण्याः ग्राम्याश्च तस्मात् ज्ञातबहुतरिचः सामान्यगिरे छन्दा गुप्तिजगिरे तस्मात् जायत तस्मात् स्वा अजायन्त रामो हन्ये तस्मात् जाता अजावयः तं यजं परहि गिरोक्षन् मुरुगं जातमगतः तेन देवा अयजन्त साध्यायिकयश्च देत्यनुरुखं जगदुः कविदाव्यकल्पयन्नामुपं किमस्यासि किं बाहु किमुरुपादाव्येति ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुपरसिर्वैश्यः प्रतिभाकुशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत
प्राणश्च मुखाग्निर्जायत नाभ्या आसीदन्तरिक्षगुं शीर्षोऽभ्यौ समवर्ततापत्यां भूमिदिशः श्रोत्रान्तरा लोकान् प्रकल्पयन्नाथपुरुषेण हमिका देवाय यमतन्वता वसन्तो स्यासीदाचङ्ग्रीम इन्द्रः शरत्कवेषु सास्यान्वरितस्त्रिः सप्तसमिदः कृताः देवा यज्ञं तन्वाना अभजन् पुरुषं पशुं माजमेनरिणमयजन्त देवास्तानि धर्माणि धर्मान्यासन्नामेहनागं महिमानः सजन्त यत्र पूर्वे साध्याः शक्तिदेवाः संवृतः पृथ्वैरसा च विश्वकर्मणः समवर्तताग्रे तस्याभितरूपमेदं वेदाहमेतं कुरुकं महान्तमाद्यवर्णं तमसः परसारमेव विद्वादिव्यमेकिनाम्यः पन्थामियते जनाय प्रजापतिश्चरति गरे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् सहस्रभुवनानि विश्वायो देवेभ्यः आत्मतेयो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मये च ब्रह्मं जनयन्तो देवाहे तद्ब्रुवन्नाद्यदैवं ब्राह्मणो प्रियास्य देवा असन्वश्रेष्ठदेशेश्च पुण्यामहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनोऽभ्यात्तं माभिसन्निधानमुं महिमान् सर्वलोकं महिमान् हरिः ओं शानो मृगवो न भीमो घना घनः क्षोभणश्चरिकणीनां वा सङ्क्रन्दनो निमिष एकवीरः शतकुसेना अरेत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण विष्णुना चुकारेण विष्णुना तदिन्द्रेण जयततसादवञ्जुरो नर इकुवस्तेन प्रश्नास्तविकीभयैसनिकङ्गिनिवशे सयुध इन्द्रो गणेन सघोषितेजोनपामो शुक्रधन्वा प्रतिहिता विरस्ता बृहस्पतैर्वदीयारेण मित्रा अपवादमानः प्रबन्धनसेनाः करुणो जुधादयन् समागमे हरियारकानाम बलविजयाय सविनः प्रवीरः सहस्रात्मादि सहमानग्रहः अविवीरो अविसपासो राजैत्रमिन्द्ररसमात्रिकरो विदविदं गोविदं वज्रबाहुं जयन्तमरकर्णन्तमयसाचिमं सजाता अनुवीरकविन्द्रगुणगामयो अनुष्ठोरकर्मम्मा अविगोत्राणि सहसागाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः पृतनाकार्योऽस्माकं इन्द्र आसामेता बृहस्पतिप्रतिणाय यः पुर एकु सोमः देवसेनानां विभञ्जनीनां जयन्तीनां मरुतो यत्त्वब्रह्मा महामनसां गुणजवानां भोगदेवानां जयता प्रतिलोभयन्ति गृहाणाङ्गमवेपरेः अविप्रेहितः सदन्तामा अवसृष्टा परापदश्रमेणमुदशिते गच्छादुर्नार्पवद्दुःखमाभिकाङ्कितजोषिः त्रेता जयता नर इन्द्रो वा शर्मयसदुःखुलाः सन्दुगाहुनादृशयाया सह असौ यासेना मरुतः परेखा प्रेणिन ओजसा स्पदमानातां कुर्वतनतसा गतेन दामेभ्यो अन्यं न जाननाय प्रवाणाः सम्पदन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरग्निः शर्मयसदुष्माः शर्मयसदुर्महर्माणि ते वर्मणा साधयामि सोमस्वाराजाभिधेनानुपस्ताम्मा उरोधपर्यो वर्णसेकौ जयन्तं त्वानुदेवामदन्तु हरिः ओं विक्राडयत्सौम्यं भवायुपदपदावरुवन्नाथातजूतो योगरक्षणीयानहरः पुपोकपुरुधा विराजति भूयजनाः
नमो
पतये नमो नमो वारिकायो कदीनां पतये नमो नमो वाणिजाय कथानां पतये नमो नमः उचे भूताय कल्पयति भक्तीनां पतये नमो नमः कृष्णाय दया धावते सुतरां पतये नमो नमः समानाय त्यागिन आप्यादिनीनां पतये नमो नमो निरङ्गिणे रघुराय श्रीनामस्तु पुष्पाणि सौमनस्य वस्तु हरिः ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु एतन्मन्त्र पुष्पाञ्जलि नमस्काराञ्च समर्पयामि तदनन्तरं पुनः पुष्पाञ्जलिम् आदाय ब्रह्मा मुरारे श्रीपुरान्तकारे भानु सदेवो मृदुतो बुधश्च गुरुर्शुक्राः समिराहुकेतु सर्वे ग्रहाशान्तिकरा भवन्तु आयुश्च वित्तं च तथा सुखं च धर्मार्थलाभौ बहुप्रदां च शत्रुक्षयं राजसु पूज्यतां च तुष्टाग्रहाः क्षेमकराः भवन्तु ॐ सूर्यशौर्यमधिकृतपदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं सद्बुद्धिर्वृद्धां सुखात्मकं सङ्कणे राहुर्बाहुबलं करोतु दत्तं केतुकुलस्कन्धने नित्यं प्रीतिकरा भवन्तु मोदे सर्वे अनुकूलाग्रहाः ॐ सूर्यादिनवग्रहेभ्यो नमः अनया पूजया सूर्यादिनवग्रहाः प्रियन्तां नाममेति जलमुत्सृजेत जलं वन्दनीयं ॐ शक्राय नमः इत्युच्चारयेत ततः श्रीशालिग्रामपूजनं हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद तपोविगुं सर्वदृक्पातचितशाङ्कुलं गुरुभगेन गुन्दमं यदूतं यजभाव्यं उतानितस्वशेषानो यतन्नेनातिरोहति एतावान् महिमातो जायाञ्च पूरुषः पादो विश्वभूतानि त्रिपादजावृतं विपादयोदपादे समर्पयामि हस्तयोदर्घयं त्रिपादूर्वपुरैः पादो देहा भवत् पुनः हतोऽपि पङ्गग्रामशासनानशने अभिर्घयं समर्पयामि ततः आचमनीयं भगो विराडजाय विराजो हरिपूरुषः प्रजातो अत्यरितसजा भूमिमतो पुरः आचमनीयं तं समर्पयामि सहस्रानीयं जलं कृतबालाः सर्वशुद्धबालो मणिबालसाश्रियाः नयतः नयताक्षुरुद्राय पशुपतये करणाय मा अवलिकारोग्रानभो रूपाः पाजन्याः शुद्धोदकस्नानं समर्पयामि ततः पयः स्नानं पयः त्रिदिव्यां पयो गणेशो पयो दिव्यं तैके पयोधाः पयस्वतिः प्रदिशः सन्तु मह्यं पयः स्नानं समर्पयामि पयः स्नानान्ते ततः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिबालसाश्विनाः शयतः शयताक्षुर्णाय पशुपतये करणाय मा अवलितारोग्रानभो रूपाः पाजन्याः शुद्धोदकस्नानं शुद्धबालाः सर्वशुद्धबालो मणिबालसाश्विनाः शयतः शयताक्षुर्णाय पशुपतये करणाय मा अवलितारोग्रानभो रूपाः पाजन्याः विक्रावणो अकारिकं विष्णोर्सुभ्यवादिनः
नद्याः सरस्वतीमपि यन्ति सत्रोत्सः सरस्वती तु पञ्चधासो देशे भवसरितः वयोदलीकृतमश्चैव मधुशर्कायर्भितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्णामि पञ्चामृतस्नानं समर्पयामि ततः शुद्धबालाः सर्वशुद्धबालो मणिलालतश्विनाः जयराय पशुपतये करणाय रौद्रानघोरूपाः पार्जन्याः महा अभिषेकः सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वसंस्कृतवात् त्रिशतशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं च भाव्यं मा उतामृतत्वशेषानो